ॐ श्रीमात्रे नमः सुमनसवन्दितसुन्दरि माधविचन्द्रसहोदरि हेममये मुनिगणवन्दितमोक्षप्रधायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदपालय माम् अयिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे माधुसूदनकामिनि धान्यलक्ष्मि सद माम् जयवरवर्णिनि वैष्णविभार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगनिपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रणुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदा माम् जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रतगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहरब्रह्मसुपूजितसेवित तापनिवारणपादयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मीरूपेण पालय माम् अयिकगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषितगाननुते सकलसुरासुरदेवमुनीश्वर मानवन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि सद माम् जयकमलासनि सद्गतिधायिनि ज्ञानविकासिनि गणमये अनुदिनमर्चितकुङ्कुमदूसरभूषितवासितवाद्यनुते कनकधरास्तुतिवैभवन्दितशङ्करदेशिकमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सद माम् प्रणतसुरेश्वरि भारति भार्गविशोकविनाशिनि रत्नमये मणिमयभूषितकर्मविभूषण शान्तिसमावृतहास्यमुखे नवनिधिधायिनि कलिमलहरिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदनकामिनि विद्यालक्ष्मि सद पालय माम् दिमि दिमि दिं दिमि दिं दिमि दिं दिमि दुन्दुभिनाद सुपूर्णमये गुम गुम गुङ्गुम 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 शङ्कनिनाद सुवाद्यनुते वेदपुराणेतिहाससुपूजितवैदिकमार्ग प्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम्